नमो नमः। इदम् आकाशवाण्याः दिल्लीकेन्द्रमस्ति। संस्कृतसौरभकार्यक्रमान्तर्गतं शृण्वन्तु विदेशेषु वर्धमानस्य संस्कृतस्य महत्त्वम् इति विषये वार्ता। अद्य अस्माभिः सह वर्तन्ते प्रोफेसर् विष्णुपद् महापात्रमहोदयाः। एते श्री लाल् बहादुर् शास्त्री संस्कृतविश्वविद्यालये नवदेहल्यां स्थिते न्यायविभागे आचार्यपदं समलङ्कुर्वन्ति। एतैः सह वार्तां करिष्यति डॉक्टर प्रवेश व्यासः। डॉक्टर प्रवेश व्यासः श्री लाल् बहादुर् शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य वास्तुशास्त्र विभागे सहायकाचार्यरूपेण कार्यं कुर्वन्ति। अद्य अस्माभिः दृश्यते यत् सम्पूर्णविश्वे संस्कृतस्य प्रचारः प्रसारश्च दृश्यते। वयं ज्ञातुम् इच्छामः कथम् अस्याः संस्कृतभाषायाः प्रसारः प्रचारश्च सम्पूर्णविश्वे दृश्यते। किमर्थं, किं कारणं तस्य? संस्कृतभाषा न केवलं भाषा मात्रम् अपि तु संस्कृतं तु देववाणी रूपेण अपि प्रसिद्धम् अस्ति। तर्हि देववाणी रूपेण यदि प्रसिद्धम् अस्ति चेत् तर्हि तत्र केषामपि साक्षात् अधिकारः नास्ति, अपि तु समग्र विश्वस्य कृते तु इयं संस्कृतवाणी सर्वेषां कल्याणकारी भवति। तत्रापि वैज्ञानिकदृष्टिः अपि अस्ति, सामाजिकदृष्टिः अपि अस्ति, नैतिकदृष्टिः अपि अस्ति। यतोहि अस्माकं भारतभूमौ केवलं संस्कृतभाषायाः उद्भवविकासः इति वक्तुं न शक्यते, अपि तु मोहेंजोदारोतः आरभ्य या सभ्यता आसीत् तासां सभ्यतायां तु संस्कृतभाषायाः एव प्रचारप्रसारः आसीत्। कुत इति चेत् यतोहि मुखं व्याकरणं श्रुतम् इति वेदाङ्गत्वेन अस्माभिः स्वीक्रियते। सत्यं। तत्रापि पाणिनिमहोदयस्य जन्मस्थानं तु आफ्घानिस्तान् मध्ये तु आसीत् इति कृत्वा तु व्याकरणस्यैव प्राधान्यं यथा अवलोक्यते। तत्रैव वास्तुकलाविषये अपि वास्तुशास्त्रं वा भवतु, ज्योतिषशास्त्रं वा भवतु, वेदाङ्गत्वेन अस्माभिः परिगण्यते। यतोहि षड् वेदाङ्गानि सन्ति, तेषां वेदाङ्गानामपि प्रायशः न केवलं भारते अपि तु विश्वेपि तस्य अवलोकनम् अस्माभिः क्रियते, प्रभावः। सत्यं महोदय। इदानीम् अस्माभिः एकैकस्य विषये चिन्तनं करणीयं। केचन विषयाः वैज्ञानिकाः सन्ति, तेषां प्रसारः दृश्यते। केचन विषयाः सामाजिकाः सन्ति, तथा च केचन विषयाः आर्थिकाः अपि भवन्ति, भाषाविज्ञानसम्बन्धिनः सन्ति। तो एकैकस्मिन् विषये यदि वयं चिन्तनं कुर्मश्चेत् प्रथमं तु संस्कृतवाङ्मये निहिता के वैज्ञानिकविषयाः सन्ति येषां सम्पूर्णविश्वे प्रचारः दृश्यते। प्रायशः न्यूटन् थ्योरी अस्माभिः स्वीक्रियते। सत्यं। परन्तु न्यूटन् महोदयस्य यत् चिन्तनम् अस्ति तत् चिन्तनं पूर्वं तु अस्माकं पिप्पलादमहोदयेपि तत्र उक्तं। यतोहि गुरुत्वमाध्याकर्षणशक्तेः कारणात् तु उपर्युक्तपदार्थानामेव अन्ते आगमनं भवति। यतोहि तत्र तु गुरुत्वमाध्याकर्षणम् अस्ति। यथा पिप्पलादेन उक्तं तथैव कणादमहर्षिः अपि वैशेषिकसूत्रे लिखितमस्ति, आद्यपतनासमवायि कारणं गुरुत्वं। तद्विषयकं यत् चिन्तनमस्ति, मन्ये तु आङ्ग्ल इण्डियानां यदा प्रभावः आसीत् भारतक्षेत्रे तादृशं तत्त्वं गृहीत्वा एव तत्र तैः स्वनामेन तत्र प्रसिद्धिः कृता इति वक्तुं शक्यते। परन्तु इदं तु वैज्ञानिकं तत्त्वम् अस्माकमेव। एवं परमाणुतः जगतः सृष्टिः भवति, तत्रापि इलेक्ट्रान्, न्यूट्रान्, प्रोटान् इत्यादिकं विच्छेदः क्रियते, गड् पार्टिकल् इति अपि वक्तुं शक्यते। परन्तु तादृशी स्थितिः तु अस्माकमेव। यतोहि न्यायशास्त्रे वा भवतु, वैशेषिकदर्शने वा भवतु, तत्रापि प्राधान्यम् अस्माभिः अवलोक्यते। न केवलं दर्शनशास्त्रे अस्माकं या कलाकृतिः आसीत् तत्रापि यद् वैज्ञानिकम् आसीत्। साम्प्रतयुगे तु प्रायशः विदेशेषु वैदेशिकैः तथा गृह्यते अपि अवलोक्यते। गृहनिर्माणवेलायां वा भवतु, तत्रापि तादृशी वैज्ञानिकी अवधारणा विद्यते। तदपि अस्माकं संस्कृते निहितमस्ति इति वक्तुं शक्यते। महोदयः, इत्यपि श्रुतं यत् वैदेशिकाः भारते यदा आगताः तदानीं संस्कृतेन साकं तेषां परिचयः जातः। तदनन्तरं तैः भारतीय प्राचीनपाण्डुलिपयः तेषु देशेषु नीताः। तदनन्तरं तेषाम् अनुवादं कृत्वा तेषां माध्यमेन तेषां ज्ञानस्य प्रचारः प्रसारः तैः तेषु देशेषु कृतं। केचन आधाराः प्राप्य तैः नूतन आविष्काराः अपि कृताः इति जनाः मन्यन्ते। तेषां विषये किम् एतत् सत्यमस्ति वा? तस्मिन्नेव काले भारतस्य या शासनप्रणाली आसीत् तेषां तु पण्डितानां वा आचार्याणां कृते तादृशम् उत्तरदायित्वं
उत्तरदायित्वं नासीत्। अत्र तु केवलम् अध्ययनम् तु विदेशेषु आगत्य एव छात्राः कृतः। अध्ययनं कृत्वा पुनः तत्र गत्वा तत्र लेबोरेटरी माध्यमेन तस्य प्रयोगशाला माध्यमेन तस्य प्रकाशनं तैः कृतम् इति कृत्वा तेषां भवति इति तैः उच्यते, परन्तु वस्तुतः तथा नास्ति। यतोहि भगवद्गीता एव पश्यन्तु, तत्रापि यादृशी अवधारणा अस्ति एव। यतोहि तत्र मन्ये तु 7 अध्याये अस्ति, युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नाबोधस्य योगः भवति दुःखः। एतादृशं यद् यौगिकं तत्त्वं भगवद्गीतायाम् अस्ति तत्तु महाभारतकालीनमेव, प्राचीनमेव। तादृशं तत्त्वं तु गृहीत्वा एव मन्ये तु पूर्वाचार्यैः पतञ्जलि महर्षिभिः तथैव लिखितं योगश्चित्तवृत्तिनिरोधः इति योगानुशासनं पद्धत्या। तस्य योगस्य वैज्ञानिक अवधारणा अस्ति शास्त्रेषु, तस्यैव परिप्रकाशनं तु प्रायशः 196 कंट्री मध्ये तथा अस्माभिः अवलोक्यते। मन्ये तु तत्र यौगिकविज्ञानमपि अस्माकमेव। सम्प्रति तु अस्माकं ये सर्वकाराः सन्ति तेषाम् उत्तरदायित्वं यदासीत् तत् मन्ये तु सम्प्रति परिपाल्यते, येन माध्यमेन एतेषु देशेषु अस्माकं योगविज्ञानस्य प्रचारः प्रसारः प्रभवति। सत्यं महोदय। इत्यपि दृश्यते यत् विदेशेषु बहुषु विश्वविद्यालयेषु अपि संस्कृतस्य तथा च संस्कृतसम्बद्धानां विविधविषयाणामपि पाठनं भवति। एतस्मिन् विषये भवन्तः किमपि प्रकाशयन्ति? प्रातःकाले प्रायशः भवद्भिः तथा उक्तं, तत्र साक्षात् नास्ति, परन्तु तत्र तु साउथ एशियन स्टडीज इति विषयम् उदीकृत्य तत्र प्रायशः विदेशेषु विश्वविद्यालयेषु अध्ययनम् अध्यापनं प्रचलति। तथैव इंडोलॉजी अपि अस्ति, नाम्नापि अध्ययनं भवति। तत्र पाणिनि ग्रामर् इति विषयम् अधिकृत्य अपि अध्ययनम् लिंग्विस्टिक्स् मध्ये तस्य अध्ययनं भाषाविज्ञानमपि भवति। परन्तु तत्र पाठन अध्यापन वेलायां तु प्रायशः मन्ये तु अस्माकं भारतीय अध्यापकाः एव तत्र गमिष्यन्ति, तत्रैव गत्वा एव तत्र अध्यापनम् अध्ययनं च कुर्वन्ति। कुतः च तत्र प्रमाणभूतरूपेण तत्र बलराम शुक्ल महोदय अपि दिल्ली विश्वविद्यालये गत्वा ईरान् देशे पाठयन्ति पाणिनि व्याकरणशास्त्रम्। एवञ्च तत्र ओमनाथ बिमली तत्र गत्वा अपि तत्र वेदान्तदर्शनस्य अध्यापनं कृतं। साम्प्रतिकयुगे अस्माभिः यद् अक्षरपुरुषोत्तमदर्शनमिति गुजरात् प्रदेशे अस्माभिः प्राप्यते, तत्र भद्रस्वामी महोदय तत्र तु भाष्यं लिखितं। प्रायशः मन्यते तत्र तु वाशिङ्ग्टन् मध्येपि अक्षरपुरुषोत्तमदर्शनस्य न केवलम् अक्षरपुरुषोत्तमदर्शनं, वेदान्तदर्शनस्य ये सम्प्रदायाः सन्ति, अर्थात् शङ्कराचार्यस्य दर्शनं, रामानुजाचार्यस्य दर्शनं, तद् उररीकृत्य अपि तत्र अध्ययनम् अध्यापनं च प्रचलति। न केवलं वेदान्तदर्शनस्य अपि तु अन्येषां दर्शनानाम् अपि वेदग्रन्थानामपि सत्यम् अध्ययनम् अध्यापनं प्रचलति। किमर्थम् इति चेत् तत्र इदं तु वक्तुं शक्यते, यथा अस्माकं शस्त्रेण रक्षिते राष्ट्रे शास्त्रचर्चा प्रवर्तते इति नियमम् उररीकृत्य यथा भारतीयैः प्रचाल्यमानाः सन्ति, तथैव प्राय साम्प्रतिके तु तस्य मुख्यं दायित्वम् अस्माकं भगवद्गीता अस्ति। जम् उररीकृत्य एव तं ग्रन्थम् उररीकृत्य एव प्रायः तादृशं रीतिं वैदेशिकाः अपि तत्र स्वीकुर्वन्ति। यतोहि गीताशास्त्रम् उत्सृज्य किमपि शास्त्रं नास्ति, तत्र सर्वेषां शास्त्राणां समावेशः भवति। न केवलम् अस्माकं दर्शनशास्त्रस्य अपि तु तत्र व्याकरणशास्त्रस्यापि, साहित्यशास्त्रस्यापि, वास्तुशास्त्रस्यापि, ज्योतिषशास्त्रस्यापि सर्वेषां शास्त्राणां तत्र नित्यत्वम् अस्ति। अतः तादृशं शास्त्रं वा भगवद्गीताम् उररीकृत्य प्रायः तत्रैव सर्वे प्रचाल्यमानं चलन्ति। किमर्थं लक्ष्यं तु एकमेव, यदि मानवजीवन कल्याणं भवेत् चेत् तर्हि तत्र समाजस्यापि कल्याणं भवितुम् अर्हति। सत्यं महोदय। इदानीम् अस्माभिः दृश्यते यत् विश्वे बहव्यः समस्याः जायमानाः सन्ति, तथा च परस्पर वैमनस्यं जनेषु दृश्यते। देशानां मध्ये वर्णकारणात्, अर्थकारणात्, भूभागकारणात् विविधकारणानि सन्ति। तेषां समाधानाय संस्कृतं किं दातुं शक्नोति सम्पूर्णविश्वं? संस्कृतस्य अस्माकं चाणक्यनीतौ एकः श्लोकः प्राप्यते, विद्वत्त्वञ्च नृपत्वञ्च नैव तुल्यं कदाचन, स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। यदि सर्वे विद्याभ्यासनीभूताः भवेत् तर्हि प्रायः आतङ्कवादस्य वा पर्यावरणस्य या समस्याः सम्प्रति प्राप्यते तस्याः समस्यायाः समाधानं कर्तुं शक्यते चेत् संस्कृतविद्या एव कर्तुं शक्यते। यतोहि वेदविद्या, वेदशास्त्रे विहितं यत् तत्त्वम् अस्ति तद् रीत्या यदि अस्माभिः कर्म क्रियते प्रायशः मन्ये तत्र तु हानिः न भवति। सत्यं साम्प्रतिकयुगे किं भवति, अर्थस्यैव प्राधान्यं। प्रकृतितः यद् अपेक्षितम् अस्ति तदेव गृहीत्वा यदि वयं चलामः चेत् तर्हि हानिः न भवति। परन्तु लोभवशात्, क्रोधवशात्, मायावशात् अस्माभिः किं क्रियते, दोधूयमानः क्रियते। अर्थात् प्रकृतितः यद् अपेक्षितम् अस्ति तद् अधिकम् अपेक्षितं क्रियते चेत् तर्हि तत्र पर्यावरणस्य हानिः भवति। एवञ्च यादृशं प्राप्यम् अस्ति तादृशं यदि दीयते तर्हि मन्ये तु समाजे तु वैमनस्यं न स्यात्। परन्तु तथा न प्राप्यते,
अत एव तत्र सामाजिकदृष्ट्या नैतिकदृष्ट्या अपि तत्र संस्कृतविद्याया यदि अध्ययनम् अध्यापनं क्रियते चेत् तर्हि मन्ये तु एतादृशी स्थितिः भवितुं नार्हति। सत्यं महोदय। एतदपि अस्ति यत् एवम् उच्यते यत् संस्कृतं सम्पूर्णविश्वस्य प्राचीनतमा भाषा वर्तते, सर्वाधिक वैज्ञानिकी भाषा अपि वर्तते। सर्वाधिक वैज्ञानिकी वर्तते एवं प्रकारेण किमर्थम् उच्यते, तथा च भाषाविदां कृते एषा भाषा कथं महत्त्वं धारयति सम्पूर्णविश्वस्य। केचन वदन्ति यत् सर्वासां भाषाणां मूलं संस्कृतभाषातः एव निःसृतः। अपि च उच्यते यत् वैज्ञानिकदृष्ट्या कम्प्यूटर् इत्यस्य कृते अपि संस्कृतभाषा सर्वाधिक वैज्ञानिकी अस्ति। तथा च अस्यां भाषायाम् एतादृशं किं वैशिष्ट्यं वर्तते यत् एतदुच्यते यत् एषा भाषा सम्पूर्णरूपेण वैज्ञानिकी भाषा वर्तते। किं वैशिष्ट्यं संस्कृतस्य? सङ्गणकदृष्ट्या यदि अस्माभिः कम्प्यूटर् इति उच्यते तद्दृष्ट्या यदि चिन्त्यते चेत् तर्हि एवं वक्तुं शक्यते, पिङ्गलाचार्यै यत् छन्दशास्त्रस्य उल्लेखः कृतः मन्ये तु तद्रीत्या एव अत्र सङ्गणकशास्त्रस्यापि तत्र विरचनं भवति। परन्तु सङ्गणकशास्त्रेण किं भवति, यदा उच्यते तद्वदेव तत्र लिपि आकारेण अस्माभिः प्राप्तुं शक्यते, उच्यते चेत् तद्वस्तु अपि प्राप्तुं शक्यते। तथैव अस्माकं विषयतः शब्दशास्त्रजाले तु अस्माकं यादृशी शाब्दबोधप्रक्रिया अस्ति तत्तु सङ्गणकभूता भवति इति विद्वद्भिः उच्यते। तदपि सत्यं। वर्णस्य यः विन्यासः विद्यते, अकार इकार इत्यादिकं महेश्वरस्य चतुर्दश सूत्राणां यो हि विन्यासः विद्यते, तत्रापि मूलमात्रेण तत्र कम्प्यूटर् इति सङ्गणकस्य एव अवधारणा विद्यते, तत्तु सत्यमेव। परन्तु एवं वक्तुं शक्यते, वास्तुदोषः यदि स्यात् तर्हि वास्तुमध्ये स्थितानां जनानामपि तत्र वैमत्यमेव भवितुम् अर्हति, मानसिकी सुदृढता भवितुं नार्हति। अत एव वास्तुशास्त्रस्यापि तत्र आवश्यकं भवति। यदि वास्तुशास्त्रं दृष्ट्या यदि अस्माभिः वास्तूनां निर्माणं क्रियते चेत् तद् वास्तूनि यदि अस्माभिः तत्र स्थीयते चेत् तर्हि मनसः शान्तित्वमपि आगच्छति। एवञ्च वातावरणमपि समीचीनं भवितुम् अर्हति। अत एव शास्त्राणां तत्र उपयोगित्वम् अस्ति, न केवलं शास्त्राणाम्। अतः संस्कृतनिहित सर्वेषां वेदकालात् आरभ्य शिल्पकलादिपर्यन्तं यादृशानां चिन्तनं तु भारतीयैः आचार्यैः महर्षिभिः तत्र चिन्तनं कृतं। तादृशं चिन्तनम् उदरीकृत्य अस्माभिः अध्ययनम् अध्यापनं क्रियते चेत् तर्हि मन्ये तु समाजे काठिन्यं नैव आगमिष्यति इति वक्तुं शक्यते। सत्यं महोदय। इदानीं दृश्यते यत् संस्कृतसम्बद्धाः बहवः विषयाः सन्ति येषाम् अस्मिन् विश्वे विविधदेशेषु प्रचारः प्रसारश्च विद्यते। तेषु योगम् एकं वर्तते। यदा योगदिवसः आरब्धः ततः परं 196 देशेषु योगस्य दिवसस्य आयोजनं भवति। तेन जनाः चिन्तयन्ति यत् अयं विषयः कुतः उद्भूतः, तस्मिन् के विषयाः सन्ति, प्राचीन के ग्रन्थाः सन्ति, कुतः अस्य आरम्भः जातः। तथैव आयुर्वेदस्यापि प्रसारः कोविड् काले अस्माभिः दृष्टः यत् एलोपैथिक् औषधयः सन्ति, तेषां किमपि कार्यं न जातं। नेचुरोपैथी द्वारा, आयुर्वेद द्वारा एव तस्य निराकरणं जातं। ज्योतिषशास्त्रे वयं पश्यामः, विविधदेशेषु जनाः इदानीं प्रसृताः सन्ति, ज्योतिष्काः तेषां समस्यानां समाधाने तत्पराः सन्ति। यूरोपे, सम्पूर्ण एशिया देशेपि तथैव वास्तुशास्त्रस्यापि प्रचारः वर्तते। तत्र दर्शनशास्त्रस्य कथं प्रयोगः सम्पूर्णविश्वे दृश्यते, एतद् अहं ज्ञातुम् इच्छामि। मस्तिष्कं यदि शून्यं स्यात् तर्हि विचित्रं विचित्रं स चिन्तयति जनः। यदि मस्तिष्के यदि शास्त्रीय चिन्तनं भवेत् चेत्, यतो हि दार्शनिकानां तु एकमेव चरमलक्ष्यं भवति मोक्षः, तदेव परमं सुखं भवति। सत्यं। परन्तु तादृशं सुखं प्राप्तये तादृशतत्त्वानामपि चिन्तनं कर्तव्यम्। आत्मतत्त्वम् अस्ति न वा, यतो हि शरीरं तु विनाशीभूतं भवति इति दार्शनिकदृष्ट्या अस्माभिः अवलोक्यते। सत्यं तत्त्वं तु आत्मतत्त्वं भवति। तर्हि आत्मकल्याणाय एव सर्वेषां शास्त्राणामपि प्रवृत्तिर्भवति। एतदर्थं दर्शनशास्त्रमपि तत्र केवलं चिन्तनपरकत्वेन नास्ति, अपि तु वैज्ञानिकत्वेन अपि अस्ति इति पूर्वमपि अस्माभिः चिन्तितं। तथैव वास्तुशास्त्रमपि केवलं शास्त्रत्वेन वक्तुं न शक्यते, तत्रापि दार्शनिकचिन्तनम् अस्ति। कथम् इत्थं कर्तुं शक्यते तदपि चिन्त्यते। एवञ्च ज्योतिष्कापि तथा कुर्वन्ति। किमर्थमिति चेत् यदि समयकाले यदि अस्माभिः तादृशं चिन्तनं क्रियते, ग्रहः यदि अन्यत्र अवस्थितिः भवति तर्हि का हानिः भवति। यदि तद् विचिन्त्य अस्माभिः तत्र चिन्तनं क्रियते तस्य अपाकरणं कथं कर्तुं शक्यते, तदपि चिन्त्य तत्रापि दार्शनिकत्वम् अस्ति। अत एव दार्शनिकत्वं नाम तत्र श्रवणं, तदनन्तरं तु मननं, तदनन्तरं निधिध्यासनं। मन्ये तु सर्वेषु शास्त्रेषु तथा प्रसिद्धिर्भवति, विदेशेषु अपि तथा प्रचलति। सत्यं महोदयः। प्राचीनकालादेव भारतस्य ऋषयः
आचार्याः आचार्यः महर्षयः विवेकानन्दं भवतु योगानन्दः वा भवतु अस्य इदानीं भविष्येपि बहु प्रचारः प्रसारः भविष्यति। भवद्भिः सह वार्तां कृत्वा अस्माकं बहु ज्ञानवर्धनं जातं। भवतां कृते बहवः धन्यवादाः। इदानीं भवद्भिः संस्कृतसौरभ कार्यक्रमान्तर्गत विदेशेषु वर्धमानस्य संस्कृतस्य महत्त्वम् इति विषये वार्ता श्रुता। प्रोफेसर् विष्णुपद महापात्र महोदयैः सह डॉक्टर प्रवेश व्यासेन वार्ता कृता। अत्रैव अयं कार्यक्रमः समाप्तिं याति। सर्वेभ्यः नमस्काराः।